गणेशपुराणं क्रीडाखण्ड 81तमोऽध्यायः। गणेशावतारः। कवच ततः सा पार्वती हृष्टा सखी जनमघान्निजं वृत्तान्तं सर्वमाचक्य हृष्टरूपोऽपि सोऽभवत्। ततत्प्रभृति सा देवी गुणेशमानसाभवत्। पश्यति स्मान्यबालं सा गुणेशोऽयं भवेदिति गृहीतुं धावति तदा तन्मात्रा सा निषिध्यते न क्वापि विश्रमं याति गुणेशध्यानतत्परा। तन्नाम जपते नित्यं तन्मयं लोकते जगत्। पप्रच्छ च सखी सर्वा गुणेशो यास्यते कदा। पित्रा मे कथितं पूर्वं व्रतमीशाप्तये शुभम्। पार्थिवस्य गणेशस्य पूजनं च यथाविधि तेन व्रतप्रभावेण प्राप्तास्मि शङ्करं प्रियम्। पुनस्तदाचरिष्यामि गुणेशप्राप्तयेऽधुना। ततो भाद्रचतुर्थ्यां सा कृत्वा मूर्तिं मुदान्विता उपचारे षोडशभिः पुपूज च गजाननी। षड्भिर्ध्यानादिकपञ्चामृतवस्त्रैरनेकशः यज्ञोपवीतगन्धैश्च धूपदीपैर्यथाविधि नानापुष्पैश्च नैवेद्यैर्नानाविधफलैरपि ताम्बूलैरार्द्रपूगैश्च लवङ्गादिसमन्वितैः दूर्वाभिश्च शमीपत्रैर्दक्षिणाभिरनेकशः आरार्तिक्यैर्विचित्रैश्च मन्त्रपुष्पैस्तवैरपि प्रदक्षिणा प्रार्थनाभिर्ब्राह्मणानां च पूजनैः परितुष्टमूर्तिरसो पार्थिवीचेतनामगात्। तदैव प्रभया तस्याः कोटिसूर्यप्रभाजिता कल्पानलार्चिर्विजितानन्तचन्द्रप्रभाहृता हतनेत्रप्रभागौरी मूर्छिता पतिता भुवि। मुहूर्तात् सावधाना सा प्रोवाच जगदीश्वरम् किं मया विकृतं देव पूजनेन च तर्कये अभिचारोऽथवा केन प्रयुक्तोऽयं न वेद्मि तम्। कथं मे विफलो यत्नो जातो देव कृपानिधे। कवच श्रुत्वेत्थं वचनं तस्याः सौम्यतेजा अभूत् प्रभुः। सा तदैवाभवद्दृष्टा बालं वीक्ष्य पुरोगतम् असंख्यवक्त्रनयनम् असंख्याङ्घ्रिशिरोधरम् असंख्यमुक्कुटं सूर्यचन्द्राग्निलोचनं विभुम् मुक्त
चिन्तामणिमयीं मालां बिभ्रन्तं दीप्तिमत्परम् अनेकायुधहस्तं च सर्वावयवसुन्दरम् दृष्ट्वा तु पार्वतीरूपं पवित्रं परमाद्भुतम् अतर्कया चेतसा सा निमील्य नयने शुभे कम्पमाणाङ्गयष्टिः सा कर्तव्यं नाभ्यपद्यत चिन्तितं किं मया दृष्टम् अरिष्टम् अद्भुतं नु किम् उन्मील्य नयने पश्य दिव्ये दृष्टिर्धरात्मजा तावच्चिवोपदिष्टं तत् अवेदी च जगाद च पार्वत्युवाच अस्यैव मायया भ्रान्ता न जानामि विभुं प्रभुम् पप्रच्छ तं ततः कस्त्वं कुत आगमनं तव किमर्थत्वं गुणेश चेत् भवितासि वदस्व मां कवच इति तद्वचनं श्रुत्वा वदत्स पुरुषो महान् स्वनेन नादयन् सर्वा दिशो विदिश एव च देव उवाच यं ध्यायसि दिवारात्रावनुष्ठानवति शुभे सोऽहं गुणेशस्ते गेहे वत्तीर्ण परमपुमान् परात्परतरो यस्मात् अवदं त्वावरार्थिनीं यास्येते पुत्रतां देवी यत्कृत्यं मे शृणुष्व तत् उभयो सेवनं कार्यं सिन्धुदैत्यविनाशनम् अमराणां पदप्राप्तिं कृत्वा यास्ये निजं पदम् कवच पीत्वा वाक्यामृतं तस्य प्रीता सा गिरिजात्मजा वाचेह परं भाग्यं परममेथफलम् नायकोऽनन्तकोटीनां ब्रह्माण्डानां विभुर्मया दृष्टश्चिदानन्दघनो यस्मात् सृष्टमनेकशः पञ्चभूतानि ब्रह्मेश हरिश्चन्द्रेन्द्रभास्कराः नक्षत्राणि च गन्धर्वा यक्षा मुनिगणाद्रुमाः शैलापक्षे गणा सर्वे भुवनानि चतुर्दश स्थावरं जङ्गमं यस्मात् सच्चेतनमचेतनम् सत्वं मम कुमारत्वं प्राप्तोऽसीति वेडम्बनम् अथ त्वां प्रार्थये देव प्राकृतो भव साम्प्रतम् येन ते लालनं कुर्यां सेवनं परमादरात् कवच यावत् वदति सैवं तु ददर्श पुरतस्तुतं षड्भुजं चन्द्रसुभगं लोचनत्रयभूषितं सुनासशुभ्रुवदनं स्थूलवक्षसमीश्वरम् ध्वजाङ्कुशोर्ध्वरेखाब्जचिह्नितं पादपङ्कजं कोटिस्फटिकसङ्काशं कोटिचन्द्रप्रभं विभुम्
हेमताराणि भान्केशान् दधन्तं बालरूपिणम् कुर्वन्तं प्रथमं शब्दं कम्पयन्तं वसुन्धरां जनास्थानानि मर्यादां तत्यजुस्तस्य शब्दतः नीरसा वृक्षनिचयाः सपल्लवचयास्तदा जाता गावो बहिः क्षीरास्त्रैलोक्यं जह्रुषे पुनः देवदुन्दुभयोनिदुः पुष्पवृष्टिरथापतत् दृष्ट्वा बालं तु गिरिजा हस्ताभ्यां जगृहे मुदा स्नापयामास पयसा तप्तेन स्नेहभावतः प्रस्नुतौ पाययामास स्तनौ परमहर्षिता शिवोऽपि जहृषि तेन शिशुना परमेनः शिवोऽपि जहृषि तेन शिशुना परमेणः इति श्रीगणेशपुराणे क्रीडाखण्डे गणेशाविर्भावो नामैकाशीतितमोऽध्यायः।